ಅಥ ಶ್ರೀವೇದವ್ಯಾಸಸಹಸ್ರನಾಮ ಸ್ತೋತ್ರಂ ಅಸ್ಯ ಶ್ರೀವೇದವ್ಯಾಸಸಹಸ್ರನಾಮಸ್ತೋತ್ರಮಂತ್ರಸ್ಯ ಬ್ರಹ್ಮಾ ಋಷಿಃ ಅನುಷ್ಟುಪ್ ಛಂದಃ ಭಗವಾನ್ ಶ್ರೀವೇದವ್ಯಾಸೋ ದೇವತಾ ಶ್ರೀ ಪರಮಾತ್ಮ ಪ್ರೀತ್ಯರ್ಥಂ ಪಾಠೇ ವಿನಿಯೋಗಃ ಅಥ ಧ್ಯಾನಂ ವಂದೇ ದೇವಂ ನಿಗಮನಿಕರೈಃ ಸ್ತೂಯಮಾನಂ ಮುನೀಂದ್ರಂ ಶ್ರೇಷ್ಠಂ ಪ್ರೇಷ್ಠಂ ನಿಖಿಲ ವಿಭುಧೈಃ ಪೂಜನೀಯಂ ಮನೋಜ್ಞಂ ನಿತ್ಯಂ ಸತ್ಯಂ ನಿಜ ಜನ ಮನೋಭೀಷ್ಟದಂ ಭೀತಿನಾಶಂ ವೇದವ್ಯಾಸಂ ಶುಭಗುಣನಿಧಿಂ ಜ್ಞಾನದಂ ಜ್ಞಾನಿಗಮ್ಯಂ ನಾರಾಯಣಂ ನಿರಾಕಾರಂ ಶುಭಾಕಾರಂ ಚಿದಾಕೃತಿಂ ನಿರ್ವಿಕಲ್ಪಂ ನಿರಾಧಾರಂ ನಿರ್ವಿಕಾರಂ ವಿಕಾರಕಂ ವೇದವ್ಯಾಸಂ ಮುನಿಶ್ರೇಷ್ಠಂ ಶುಕತಾತಂ ಸುರಾಧಿಪಂ ವೇದಗಮ್ಯಂ ವಿಧಾತಾರಂ ವಿದ್ವಾಂಸಂ ವೇದವೇದಕಂ ಆನಂದಂ ಅಮರಾರಿಘ್ನಂ ದುರಾರಾಧ್ಯಂ ಜನಾರ್ದನಂ ಆರಾಧಿತಂ ಸುರಾರಾಧ್ಯಂ ನಿರಂಜನಮನಾಮಯಂ ವೇದ್ಯಂ ವೇದವಿದಂ ದೇವಂ ವಂದ್ಯಂ ವೇದಾಂತವೇದಿತಂ ವಾಸವೀತನಯಂ ವ್ಯಾಸಂ ವಾಸವಾನುಜಮೀಶ್ವರಂ ಪೀತಾಂಬರಂ ಕಂಜನಾಭಂ ಅಜತಾತಂ ಸುಖಸ್ತುತಂ ವಾಸುದೇವಂ ವಾಮದೇವಂ ವಾಗೀಶ್ವರಮಕಂಪಿನಂ ವೇದಾತೀತಂ ವಾಗತೀತಂ ವೇದವಾಕ್ಪ್ರತಿಪಾದಿತಂ ವೇದೋದ್ಧರಂ ಮೀನರೂಪಂ ಅನಿರೂಪ್ಯಂ ಸದಾಶಿವಂ ವೇದಾಧಾರಂ ಸದಾಧಾರಂ ಧರಾಪತಿಮತೀಂದ್ರಿಯಂ ವಿಧಿಂ ವಿಶ್ವಸೃಜಂ ವಿಶ್ವಂ ಧಾತಾರಂ ಪುರುಷೋತ್ತಮಂ ಜಗದಾದಿಂ ಜಗನ್ನಾಥಂ ಜಗದ್ವಂದ್ಯಂ ಜಗತ್ಪತಿಂ ಜಗತ್ಪಾಲಂ ಪ್ರಪಂಚಾಸ್ಯಂ ಜಗತ್ಕಾರಣಕಾರಣಂ ಪದ್ಮನಾಭಂ ಸಹಸ್ರಾಕ್ಷಂ ಶತಾನಂದಂ ಸನಾತನಂ ಅಭಿರಾಮಂ ಪರಾತ್ಮಾನಂ ವೇದರಾಜಂ ಯದೂದ್ವಹಂ ಋಷಿಕೇಶಂ ದಯಾಸಿಂಧುಂ ರಾಮಚಂದ್ರಂ ರಮಾಧವಂ ಪರಾತ್ಪರಂ ರಾಘವೇಂದ್ರಂ ಯಾದವೇಂದ್ರಂ ಶುಭಾವಹಂ ವಿಘ್ನೇಶ್ವರಂ ತಪೋಮೂರ್ತಿಂ ಮಾಧವಂ ಮಧುಸೂದನಂ ಕೇಶವಂ ಕೇಶಿಸಂಹಾರಂ ರುಕ್ಮವರ್ಣಂ ಮಹಾಮತಿಂ ಉತ್ಪಾದಕಂ ಪುರಾಣಜ್ಞಂ ವಾಮನಂ ಕಾಮಿನೀ ಪ್ರಿಯಂ ಗೋವಿಂದಂ ಗೋಕುಲಾನಂದಂ ರಾಜರಾಜಮನಿಂದಿತಂ ಚತುರ್ಭುಜಂ ಚತುರ್ವ್ಯೂಹಂ ಶ್ರೀಧರಂ ಶ್ರೀವಿಭಾವನಂ ಪ್ರದ್ಯುಮ್ನಂ ಬದರೀವಾಸಂ ಅನಿರುದ್ಧಂ ಕೃಪಾನಿಧಿಂ ಸತ್ಯಸ್ವರೂಪಮವ್ಯಕ್ತಂ ಚತುರ್ಮುಖನುತಿಪ್ರಿಯಂ ಸ್ಮಿತಾನನಂ ಚಂದ್ರಮುಖಂ ಸತ್ಯಸಂಕಲ್ಪಮಚ್ಯುತಂ ವಿಶ್ವಾದಿಮಧ್ಯನಿಧನಂ ಸತ್ಯಭಾಮೇಶಮುನ್ನತಂ ಸತ್ಯಪ್ರತಿಷ್ಠಮುತ್ಸಾಹಂ ಅನಾದಿನಿಧನಂ ಪರಂ ಅಂತರ್ಯಾಮಿಣಮಾತ್ಮಾನಂ ಅಂತರಾತ್ಮಾನಮುತ್ತಮಂ ಪರಮಾತ್ಮಾನಮಾನಂದಂ ಪ್ರೇಯಸಂ ಜೀವಜೀವನಂ ಕೃಷ್ಣಾಪ್ರಿಯಂ ಜಿಷ್ಣುಸಖಂ ಪರಮಂ ಪರಮೇಷ್ಠಿನಂ ಪರಮಾನಂದಮುದ್ಯುಕ್ತಂ ವೃಷ್ಣಿವಂಶಪ್ರದೀಪಕಂ ಭಕ್ತಿಗಮ್ಯಂ ಮಾರಮಣಂ ಭರ್ತಾರಂ ಭಕ್ತಮುಕ್ತಿದಂ ಅಜ್ಞಾನದೂರಂ ಜ್ಞಾತಾರಂ ಅನಂತಶಿರಸಂ ಗುರುಂ ಅಗಸ್ತ್ಯಪ್ರಿಯಮಾರಾಧ್ಯಂ ಆದಿಂ ಪರಮಮಂಗಲಂ ಅಣುಮನಂತನಾಮಾನಂ ಅಜ್ಞಾನಹರಮಾಗಮಂ ಜ್ಞಾನಾತ್ಮನಂ ಮಹಾಮಾಯಂ ಮಹಾಂತಂ ಪರಮೇಶ್ವರಂ ನಿರ್ಗುಣಂ ಸದ್ಗುಣಾಕಾರಂ ಮಾಯಾತೀತಂ ಜಗತ್ಪ್ರಭುಂ ಪರಮೇಶಂ ಪ್ರಿಯಂ ಪೂರ್ಣಂ ಬ್ರಾಹ್ಮಣಂ ಬ್ರಾಹ್ಮಣಪ್ರಿಯಂ ಅನಂತಂ ಗುಣಭೂಮಾನಂ ಸನಕಾದಿ ಪ್ರಭೂಜಿತಂ ದಾಮೋದರಂ ದಮೋಪೇತಂ
రమేశం వెంకటేశ్వరం కళ్యాణగుణమీశానం కాళకాళం శివస్తుతం బ్రహ్మణ్యదేవం బ్రహ్మాణం క్షత్రియం క్షత్రియాంతకం భార్గవం బ్రాహ్మణశ్రేష్టం విశ్వేశం విశ్వవందితం విశ్వరూపం విశ్వనాథం సత్స్వరూపం గుణాకరం సదానందం చిదానందం వెంకటేశం సురేశ్వరం సంకర్షణం నిమ్ననాభిం జామదగ్నిం మురాంతకం భూవరాహం భూపతీంద్రం భూపవృంద విరాజితం భక్తపాలం సురారిఘ్నం నృసింహం మనోహరం దోషదూరం దోషనాశం భీతినాశాభయప్రదం మనోరమం మాననీయం మారతాతం మదాపహం ఇందిరేశం సుందరాంగం కుందదంతం సుఖప్రదం అరిందమం మహాదేవం మంజువాణిం మనోమయం విశ్వంభరం శంభునాథం భగవంతం నియామకం విద్యాప్రదం ప్రాణమయం ఓజస్వినమధోక్షజం ధన్వంతరిం చారునేత్రం ఆయుర్వేదవిదం హరిం జితక్రోధం త్రిలోకేశం విలాసినమనుత్తమం వసుప్రదం ధర్మరాజం సవప్రియమయోనిజం మనోజవం తీర్థకరం జితామిత్రం కృతాగమం సుదర్శనం మంగళదం పవమానం బలిప్రియం త్రివిక్రమం త్రికాలజ్ఞం చతుర్వేదవిభాజకం ద్వైపాయనం ధర్మనిష్టం రామభద్రం మునీశ్వరం శివానందం చిదానందం పూర్ణానందం జితాఖిలం మహామఖం మహాభోగం మహాశక్తిం మహాద్యుతిం శ్రీనివాసం బ్రహ్మవిదం ఉద్ధారకమఘాపహం ధనుర్ధరం ధనుర్వేద విదం కామిద కామదం కమనీయం కామతాతం సోమవంశ విభూషణం రావణారిం జానకీశం రామం లోకమనోహరం సుబ్రహ్మణ్యం కోమలాంగం పరమార్థం పరాయణం గదాధరం శంఖపాణిం చక్రపాణిం నరోత్తమం అంతరంగం రంగనాథం పాండురంగం రఘుత్తమం సీతాపతిం రుక్మిణీశం నిత్యానందం జగద్గురుం కాలాతీతం కంజధరం కళ్యాణదమనిర్జితం జితారాతిం జయంతారిం కుంభకర్ణవిదారణం భూతాత్మానం విజిజ్ఞాస్యం మహావిష్ణుం మలాపహం మాలాధరం కష్టహరం ఏకాత్మానం కళానిధిం ఆనందినం సహస్రోల్కం సహస్రాదిత్యసన్నిభం ఓషధీశం దేవదేవం వటురూపం వరప్రదం సంహర్తారం ప్రకర్తారం వికర్తారం శృతీశ్వరం ఐతరేయం మారుతీశం గోకులేశం నిరంతరం నిరంకుశం నిరాతంకం నిర్నిమేషం స్మృతీశ్వరం సంస్కర్తారం అనిర్విణ్ణం అవిచ్ఛిన్నం ఇలాపతిం ప్రాణనాథం ప్రేష్టతమం అప్రమేయం భవోద్భవం గంగోద్భవం గయాక్షేత్ర వాసినం శ్రీనికేతనం శాస్త్రయోనిం పోషితారం శాసితారం తమోహరం జ్ఞానప్రదం నియంతారం భవబంధ విమోచకం వరాహం వేణుగోపాలం అరుణం పూర్వషడ్గుణం అగదంకారం అక్రూరం ఉదారం వేదభాసకం సత్యవ్రతం ప్రలంభగ్నం మకారం భవమోచకం ఉద్యమప్రియమక్షోభ్యం శింశుమారం మృడార్చితం తైజసం త్రిగుణాతీతం ఛందోగమ్యం గతిప్రదం మహీవాసం మహావీరం ఉపేంద్రం నరకాంతకం విద్యాధినాథం నిష్కామం అకారం కపిపాలకం కపిలం నతమందారం అజితం భవభూజితం అనంతగుణమాదిత్యం దేవం పరశుధారిణం
ब्रह्मर्षिपूजितं कृष्णं जानकी जीवनं रघुं जाह्नवीजनकं शान्तं कूर्मं पतितपावनं प्रमाणप्रमितं दान्तं प्रणतार्तिहरं शमं इष्टदायकमेष्टव्यं प्रसन्नवदनं वरम् अनाथपालनं धीरं कष्टहारकमीप्सितं अनेकमूर्तिमाधारं राज्ञं वरुणपूजितं दिक्पालोपासितं गम्यं उपकारकमाश्रितं वरेण्यं कमलानाथं प्रज्ञानं भक्तवत्सलं नागशायिनमीशेषं शान्तिदं प्राज्ञमानितं लक्ष्मीपतिं दीनबन्धुं वागीशं वाग्विशारदं भवघ्नं पुण्डरीकाक्षं शाश्वतं शुभलक्षणं देवेन्द्रवन्दितं विष्णुं चन्द्रं राहुशिरोहरं चण्डप्रतापं दृष्टारं गोवर्धनधरं दमं पराजिताखिलं तुर्यं अनिष्टमपराजितं परब्रह्माणमुत्कर्षं अपारं शार्ङ्गधारिणं लोकाभिरामं श्रीरामं रमारमणमक्षरं देवाधिदेवमोङ्कारं कल्पनातीतमव्ययं प्रमेयतमम् अच्छेद्यम् आनन्दमयमाततं विज्ञानमयमाकाशम् अधिष्ठातारमद्भुतं सुन्दरं जानकी जानीं राघवं रघुनन्दनं राक्षसान्वयसंहारं ताटकाघातिनं यमं प्रसन्नेन्दुमुखं कान्तं गोपालं गोपबालकं पुराणपुरुषं कालं गोपबालकपालकं वसुन्धरावरं कामं ऊर्जमण्डजवाहनम् उच्चमक्षयतूणीरम् ऊर्ध्वमीतिविनाशिनम् चक्रधारितनक्रास्यम् मन्दराद्रिविधारकम् शाश्वतानन्ददातारम् शश्वदेकस्वरूपिणम् श्वेतद्वीपकृतावासम् चराचरनियामकम् सत्यव्रतेष्टदं मत्स्यं देवेन्द्रमदहारिणम् उपासकेष्टदातारं चारुचामरवीजितं काळीयोरगदर्पघ्नं बलरामानुजं बलं किरीटाङ्गदकेयूर हारभूषणभूषितं चराचरमनोहारी मुरळीमधुरस्वरं चक्रिणं सज्जनसखम् वन्दितं हनुमत्प्रभुं भ्राजकं सिद्धिदं सिद्धं शासकं शङ्करं शुभम् औत्तानपादिवरदं कलिकल्मषनाशनं काकासुराक्षिहर्तारं खरदूषणमारणं श्रीकरं श्रीनिधिं श्रीशं श्रेयसं पुण्यकीर्तनम् अमृतम् अमरारिघ्नम् अभयं शोधकं प्रभुम् वन्दारुजनमन्दारं वृन्दावनविहारिणं वृन्दारकगणाध्यक्षं वनमालाविभूषितं कर्तारम् अनलं पालम् अश्वत्थं शोकनाशनं प्रकाशमनघं भद्रं सममौरसमुज्ज्वलं मुरलीगानमाधुर्य कर्षिताखिलगोकुलम् आकृष्टगोपिकागोप चित्तं मोहकमोहनम् अमरं दुर्गमं शूरम् अमोघं मेघसुस्वरम् अचिन्त्यं कल्किनं घोरम् अन्तकं दुरान्तकं स्मितमोहितब्रह्मादि देवं भागवतप्रियं शङ्खचक्रगदापद्मा धारिणं गरुडध्वजम् अंशिनं दिव्यकमठं कारणं करुणाकरम् अनिलं नारदनुतं कामिनं जितमन्मथम् इच्छामात्रविसृष्टारं विश्वामित्रमखावनं कमलापाङ्गसन्तुष्टं कमलायतलोचनं नन्दगोपसुतं नन्दं लीलाकेणीविनोदिनं विधीशमुखगीर्वाण याज्ञाविर्भूतमक्षयं विद्याधरविमोक्तारं वेणुगानविशारदं
स्वप्रकाशं वीतभयम् उपास्यं मङ्गलायुधं करीन्द्रवरदं शुद्धं दृश्यं पद्मावती प्रियं अहल्योद्धारकं भावं शिवं नागारिवाहनं सुबाहुमारकं भीमं भवाम्बोधिघटोद्भवम् अक्रूरवरदं भव्यं भीमोपासितविग्रहम् अम्बरान्तधृतिं साम्ब तातं जाम्बवती प्रियम् अयोध्यापालकं वीरम् अघासुरविनाशकं करुणाभरणं भूतिं कबन्धोद्धारकं धृतिं कपालिपूजितं पूज्यं जटावल्कलधारिणं सीताचकोरिशशिनं रुक्मिणीचातकाम्बुधं सत्यामयूरीस्तनितं कालिन्दीकोकिलामधुं ब्रह्मसूत्रप्रणेतारं त्रातारं त्रिजगत्पतिं पुराणं पुरुषं पारं सत्यं सत्यपराक्रमं ब्रह्मर्षिसेवितं ब्रह्म ब्रह्मेशानादिसंस्तुतं देवर्षिनारदप्रेष्टं पुराणप्रतिपादितं पारगं ज्ञानदं ज्ञेयं मुकुन्दं मोक्षदायकं सेव्यं हासयुक्तास्याब्जम् अज्ञानदम् अधीश्वरम् हंसं सर्वविजिज्ञासं लीलामानुषविग्रहं पाराशरं पराराध्यं शिष्टं विज्ञानरोषिषं योगीन्द्रं त्यागिनं यज्ञं यज्ञापूर्वप्रदायकं यज्ञेशं यज्ञभोक्तारं नित्यतृप्तं रघुद्वहं यवनाधिपहन्तारम् इन्द्रम् इन्द्रादिवन्दितम् क्षयापस्माररोगादि नाशकं क्षेमदायकं पृथुं पृथुगुणं गूढं पूर्वदेवभयानकं योगिनं योगदं योग्यं शारदेन्दुमुखश्रियं पूर्णं मायाविनं मारं हिरण्याक्षनिषूदनं सनत्कुमारं गतिदं मुचुकुन्देष्टदायकं निशाचरेशसंहारं निशाकरमुखाम्बुजं दिनेशं मध्वहृत्कञ्ज दिनेशं रविविक्रमम् अन्नमन्नादमक्षुण्णं भक्तकार्योद्यमप्रियं प्रपन्नपालनरतं रवीन्दुनयनं जयं कामारिपूजितं कूटं काकपक्षधरं हरम् कारुण्यविग्रहं कोलं कामिनी कामदं गतिं कालिन्दीनाथमजरं कुमारं कुन्तलालकं कुशलं किन्नरनुतं कूटस्थं कुसुमप्रियं केवलं कौस्तुभधरं कोविदं कोमलाधरं कौरवेश्वरदर्पघ्नं कृष्णासङ्कष्टनाशनं कैवल्यदायकं गुह्यं कौसल्योत्सङ्गखेलनं गीर्वाणवन्दितं गीतं गहनं गुहसेवितं कोदण्डरामं गम्भीरं गेयं गङ्गाजलप्रियं कीटमोक्षप्रदं खर्वं खरग्नं खरनिग्रहं गर्गप्रियं गीतरतं गण्डकीतीरवासिनं गण्डकीगर्भसम्भूतम् गन्धमादनसेवितं गुहाप्रविष्टं चतुरं गोहितं गतिदायकं गात्रं गङ्गाधराराध्यं गुरुसेवापरायणं गोपबालप्रियं गोपी सङ्गतं नन्दनन्दनं गोपीप्रियं घनानन्दं गोपीवस्त्रापहारिणं गोवर्धनं घनप्रज्ञं गोष्पदीकृतवारिधिं गोपबालार्थिताशेष दायकं गौतमप्रियं गौरीरमणहृत्कञ्ज सूर्यं गोकुलपालकं चतुरूपं चञ्चलाक्षं चिन्मयं चालकं चलं चयं चतुर्गतिं चित्ता हारकस्मितसुन्दरं चराचरनियन्तारं चराचरमनोहरं छन्दोमयं चण्डबाणं छन्दोगम्यं जयप्रदं चेतनं चित्रचरितं छान्दोग्यप्रतिपादितं
जटायु मोक्षदं जुष्टं ज्येष्ठं चाणूरमर्धनं जटायु स्तुति संतुष्टं स्वच्छंदं जाड्यहारिणं जन्म मृत्युहरं जन्म मृत्युदूरं जितामयं जपाकुसुम संकाशं जांबूनदनिभान्वरं जलक्रीडा समासक्तं जीवजालनियामकं जांबवत्सेवितं जानकी प्रियं तापत्रयापहं तापसाराधितं तुष्टं तारापतिनिषूदनं तारकं तालभेतारं दण्डकारण्यवासिनं तत्त्वं तत्त्वविदं तथ्यं तोषकं तत्त्ववेदकं त्रिदशाधिपसंतोष दायकं दनुजान्तकं दमनं दानभोक्तारं दातारं दीनवत्सलं दीनबन्धुं दीनपालं दन्तवक्रविनिग्रहं दयामयं दुःखदूरं दुःखदं दुःखनाशनं दुःसहं दुर्धरं दूरं दुर्दमं दूरदर्शिनं दुष्टशोषं शिष्टपोषं दुर्लभं दुरतिक्रमं दिगन्तकीर्तिं दर्पघ्नं दिक्पालं दासपालकं दोर्दण्डनाशिताशेष शिष्टवैरीततिं ततं दासयोगक्षेमवहं देवकी वसुदेवजं देवकी वत्सलं देव भूतिगर्भसमुद्भवं देशकालानवच्छिन्नं दशाननशिरोहरं द्वारकेशं दाशरथिं दिलीपान्वयसंभवं दूरीकृतस्वभक्तार्तिं द्रौपदीमानरक्षकं दिव्यसिंहं द्रुतगीतं दैत्योदरविदारकं दत्तात्रेयं धर्मपालं दक्षिणं दधिवामनं धर्मवेद्यं धर्मगुरुं धर्मं धर्मिष्ठपालकं धीमन्तं धारकं दक्षं धृतधार्यं धनाधिपं नवनीतप्रियं नम्यं नन्दनं नन्दितावरं नन्दिताखिलभूदेवं नतं नन्दकखड्गिनं नीलजीमूतसङ्काशं धेनुकासुरभञ्जनं निर्दोषं निर्मलानन्दं नटनं नित्यनूतनं निर्मलानन्ददातारं नूपुरारवसुन्दरं नुतितुष्टं नित्यमुक्तं निगमप्रतिपादितं नायकं नृगमोक्तारं नृसिंहं पीतवाससं निर्लिप्तं नृपतिं पुष्टं पोषकं प्रणतं नुतं प्रपञ्चनाशकं प्राणं पञ्चप्राणनियामकं प्रपञ्चसारं प्रत्यक्षं प्रस्तुतं प्रपितामहं प्रणताखिलक्लेशघ्नं प्राणनाथं प्रभाकरं प्रमाणं पूरकं धीरं परोक्षं पार्थसारथिं प्रभूतं प्रभवं प्राप्यं सर्वतत्त्वाभिमानिनं प्रणवं परमोत्कर्षं प्रकर्षं प्राणिजीवनं ध्येयं प्रपन्नार्तिहरं प्रसिद्धं बादरायणं पुष्पालङ्कारसन्तृप्तं प्रसन्नं फलदं फलं प्रकृत्यतीतं भूमीशं पारिजातापहारिणं बालकृष्णं बाललीला लोलं भरतसेवितं फणीशयनं मान्यं भासकं भक्तवत्सलं भारतीनाथरमणं भौमासुरविनाशिनं भूभारहारिणं भूप वन्दितं भूतभावनं भास्करं भूपतिं लक्ष्यं मुरारिं भीष्ममुक्तिदं यशोदामोददातारं प्लुतं पापापहारिणं मुक्ताश्रयं रोगदूरं रसिकं रोगनाशकं यमिनं मोक्षदं रम्यं यमलार्जुनभञ्जनं वरिष्ठं शिवदं वज्रं शर्मिष्ठं शोधनं विभुं वसिष्ठं शोभनं शौरिं सिद्धार्थं सरसं सहं सुवर्णवाहनं स्वस्थं हरकोदण्डभञ्जनं रणभीमं मृत्युमृत्युं विभीषणवरप्रदं शेषाद्रिवरसंवासं मांगल्यदगुणाकरं
शरणेत परित्राण योगक्षेमवहं नयम् दिव्योपचार संसेव्यम् विप्रपत्नी वरप्रदम् भक्ता ज्ञानादिदोषघ्न नामधेयं भवान्तकम् सुग्रीवमित्रं सौमित्री सेवितं हनुमत्प्रियं शबरी दत्तबदरी फलभोक्तारमुद्यमं ह्रस्वमाण्डूकेय नाम मुनिमानसखेलनं तृणीकृततृणावर्तं पूतनाजीवितान्तकं नन्दगोपयशोदाहृत पङ्कजोत्कचभास्करं कोटिसूर्येन्दुसङ्काशं कल्याणाद्भुतविग्रहम् उद्यदादित्यसङ्काशम् जटावलयशोभितम् कानीनम् करुणापूर्णम् प्रसन्नमुखपङ्कजम् तापसन्तापरहितम् तापत्रयविनाशिनम् रणत्रयविमोक्तारम् ऋषभम् तापसाश्रितम् महाभारतकर्तारम् कुरुवंशसमुद्भवम् अष्टादशपुराणाब्ज मालाकारं सुमालिनं विचित्रगुणसम्पूर्णं पवित्रचरिताश्रयं सन्मित्रं दनुजामित्रं ज्ञानाभयदपाणिनं श्रीपतिं सत्पतिं श्रीदं अनन्तश्रीप्रदायकं तेजोनिर्जितबालार्कं श्रीमन्तं श्रीमदाननं श्रीवत्सशोभितोरस्कं वनमालाविभूषितम् मोहिताशेषचिद्रूपम् प्रपन्नसुरपादपम् सीतारामम् स्वयम् जातम् सत्यवाचम् समर्चितम् सुशीलम् सुस्मितम् सौम्यम् सोमम् सत्यवतीसुतम् वन्दे भक्त्यामुदा नित्यम् कर्तुम् दुस्तरसंसृतिम् प्रार्थये च दृढाम् भक्तिम् श्रीशे श्रीवासवीसुते स्तोत्रेणानेन यो नित्यम् सौति सत्यवती सुतम् सोभयं विन्दते ज्ञानम् अन्ते च परमां गतिम्।